जय। हे जिनवर सुख शांति शांति कलश करता तारक खंडित भक्ति से मिले शांत शिवधाम। ओम नमो हरिहंतानम नमो सिद्धानम नमो ऐर्यानम नमो वजैनम नमो लोय सभ्य साउनम ओम नमो रते भगवते श्रीमते प्रशिक्षणा से दोष कलमशाय दिव्य तेजो मूर्ति नमः अनंत गुण शक्ति संपन्नाय श्री ऋषभ देवात्मा वीर प्रियंत चतुर्स्थितंकराय नमः। सर्व सब रोगोपद्रविनान्य सर्पाविनान्य सम्य ज्ञान प्रकाशनाय स्वादवाधरम परिवर्धनाय एकांत मिथ्यातम विनाशनाय रत्नत्रय परिवर्धनाय वस्तु स्वभाव प्राप्ताय सर्वारि शांति कराय सर्व निपु विनाशनाय सर्व का समाको पत्र विनाशक श्रावक साधु धर्म परिवर्धनाय मुनि आर्यका श्रावक श्राविका चतुर्विध संरक्षणाय मम सर्व विघ्न विनाशनाय सवृद्धि सिद्धि सुख संपदा शांति परिवर्तनाय ओम ह्रां ह्रीं ह्रूं ब्रह्मस्य औष शांते कुरु कुरु स्वा तुष्टि पुष्टिं कुरु कुरु स्वा संपूजकानां प्रतिपालकानां यतीन्द्र सामान्य तपोधनानां देशस्य राष्ट्रस्य पुरुषस्य राज्ञे करोति शांति भगवंजन शांतिदार जिनवर पश्चिनाय महाअर्घर पितकरो सन्मति सम्मुनाय ओम रम शांति दायंत श्री 1008 शांतिनाथ भगवान के जन्म कल्याणक भगवान के तप कल्याणक भगवान के मोक्ष कल्याणक को मेरा मन वचन काय से बारंबार नमस्कार हो जलादि अर्घम निर्पामते।